ॐ क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लप्तासनस्त स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्ग शुभ्रैरभ्रैरदभ्रैरुपरि पीयूषवर्षैः आनन्दी नः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्द भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाशिरोज्जौर्मुखमसि दहनो यस्य वासोऽयमब्धि अन्तस्तं यज्ञविश्वं सुरनरखगो भोगी गन्धर्वदैत्वैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृज्जानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं न शङ्खचक्रं न किरीटकुण्डलं न पीतवस्त्रं सरसीरुहेक्षणं न हारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनम् अम्बुदश्यामम् आयताक्षम् अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये।